विरिञ्चिः पञ्चत्वं रजति हरिराप्नोति विरतिं विनाशं कीनाशो भजति धनदो याति निधनं वितन्द्री माहेन्द्री विततिरपि सम्मीलितदृशा महासंहारेऽस्मिन् विहरति सति त्वत्पति रसौ जपो जल्पः शिल्पं सकलमपि मुद्रा विरचना गतिः प्रादक्षिण्यक्रमणमशनाद्याहुतिविधिः प्रणामः संवेशः सुखमखिलमात्मर्पणदृशा सपर्यायः तव भवतु यन्मे विलसितं सुधामप्यास्वाद्य प्रतिभयजरामृत्यहरणीं विपद्यन्ते विश्वे विधिशत मखाद्यादिविषयदः करालं यत्क्ष्वेलं कबलितवतः कालाकलनान शम्भोस्तन्मूलं तव जननि ताटङ्कमहिमा किरीटं वैरञ्चिं परिहरपुरः कैटभभिदः कठोरे कोटीरे स्खलसीज्जहि जम्भारिमकुटं प्रणम्रेष्वेतेषु प्रसभमुपयातस्य भवनं भवस्याभ्युत्थाने तव परिजनोक्तिर्विजयते स्वदेहोद्भूताभिः गृणिभिरणिं माद्याभिरभितो निषेव्ये नित्ये त्वाम् अहमिति सदा भावयति यः किमाश्चर्यं तस्य त्रिनयनसमृद्धिं तृणयतो महासंवर्ताग्निः विरचयति नीराजनविधिं चतुष्षष्ट्या तन्त्रैः सकलमभिसन्धाय भुवनं स्थितस्तत्तत् सिद्धिप्रसवपरतन्त्रैः पशुपतिः पुनस्त्वन्निर्बन्धात् अखिलपुरुषार्थैकघटनास्त्वतन्त्रं ते तन्त्रं क्षितितलमवातीतरदीदं शिवः शक्तिः कामः क्षितिरतः रविः शीतकिरणः स्मरो हंसः शुक्रः तदनु च परामारहरयः अमी हृल्लेखाभिः तिसृभिरवसानेषु घटिताः भजन्ते वर्णास्ते तव जननि नामावयवताम् स्मरं योनिं लक्ष्मीं त्रितयमिदमादौ तव मनोः निधायैके नित्ये निरवधिमः भोगरसिकाः भजन्ति त्वां चिन्तामणि गुणनिबद्धाक्षवलयाः शिवाग्नौ जुह्वानाः सुरभिघृतदाराहुतिशतैः शरीरं त्वं शम्भोः शशिमिहिरवरवक्षोरुहयुगं तवात्मानं मन्ये भगवति नवात्मानमनघम् अतः शेषः शेषीत्ययमुभय साधारणतया स्थितः सम्बन्धो वां समरसपरानन्दपरयोः मनस्त्वं व्योम त्वं मरुदसि मरुत्सारथि रसित्वमापस्त्वं भूमिः त्वयि परिणतायां नहि परं त्वमेव स्वात्मानं परिणमयितुं विश्ववपुषा चिदानन्दाकारं
शिवयुवतिभावेन बिभ्रूषे।